विश्वसारतन्त्रमहागणेशकवचम्। ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये। पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात्। अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत्। सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। आमोदश्च शिरः पातु प्रमोदश्च शिरोपरि। सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिप। गणग्रीडश्चक्षुर्युगं नासायां गणनायकः। गणक्रीडाचितः पातु वदने सर्वसिद्धये। जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा। विघ्नेशो हृदये पातु विघ्ननाशश्च वक्षसि। गणानां नायकः पातु बाहुयुग्मे सदा मम। विघ्नकर्ता च उदरे विघ्नहर्ता च लिङ्गके। गजवक्त्रः कटीदेशे एकदन्तो नितम्बके। लम्बोदरः सदा पातु गुह्यदेशे ममारुण। व्यालयज्ञोपवीतीमां पातु पादयुगे सदा। जापकः सर्वदा पातु जानुजङ्घे गणाधिपः। हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः। यैदं पठेन्नित्यं गणेशस्य महेश्वरी। कवचं सर्वसिद्ध्याख्यं सर्वविघ्नविनाशनम्। सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनम्। सर्वसम्पत्प्रदं साक्षात् सर्वशत्रुक्षयङ्करम्। ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकाधयः। पठनाद्धारणादेव नाशमायान्ति तत्क्षणात्। धनधान्यकरं देवी कवचं सुरपूजितम्। समो नास्ति महेशानि त्रैलोक्यकवचस्य च। हारिद्रस्य महेशानि कवचस्य च भूतये। किमन्यैरसता लाभैर्यत्रायुर्व्ययतामियाम्।